अथ ऋणमोचनमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्रवणहर्ता धनप्रदः, स्तरासनो महाकायः सर्वकामविरोधकः, लोहितो लोहिताक्षस्रवसामगानां कृपाकरः, धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः, अङ्गारको यमस्त्रेवैव सर्वरोगभहारकः, वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्, ऋणं न जायते तस्य धनं शीघ्रं वाप्नुयात्। धरणे गर्भसम्भूतं विद्युत्कान्तिसम्प्रभां, कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्य तत्पठनीयं सदा निभिः, नातेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारक महाभाग भगवन् भक्तवत्सल, त्वां नामी ममाशीष मृणमाशु विनाशय। रणरोगादिदारिद्र्यं ये चापि मृत्यवः, भायाकलेत्मनस्तापं नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मना, तुष्टो ददासि साम्राज्यं हृष्टो हरसि तत्क्षणात्। वीरञ्चि चक्रविष्णूनां मनुष्याणां तु का कथा, तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः, ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः। एभिर्द्वादशाभिः श्लोकैर्यः स्तुतं च धरासुतं, महतीं श्रियमाप्नोति यः परो धनदो युवा। ॐ श्रीस्कन्दपुराणे भार्गवप्रोक्तं ऋणमोचनमङ्गलस्तोत्रम्।